श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। अतीतानेकेषु अध्यायेषु योगेश्वरेण श्रीकृष्णेन ज्ञानस्य स्वरूपं सरहस्यं सुस्पष्टम् अकारि। चतुर्थाध्यायस्य 29तमे श्लोके तेन उदीरितं यत् येन पुरुषेण ससम्पूर्णतातः कृतारम्भः नियतकर्मणः आचरणस्य क्रमशः शनैः शनैः उन्नयने प्राप्ते सति प्राज्ञं सूक्ष्मत्वं प्रापितं येन कामना संकल्पयोः सर्वथा अभवत् उपशमः तदानीं स यज्ज्ञातुं कामयते तस्य अनुभूतिः प्रत्यक्षायते। तस्य अनुभूतेः नाम अस्ति ज्ञानम्। 13 अध्याये ज्ञानस्य सविस्तरं परिभाषा पल्लविता योगेश्वरेण। अध्यात्मज्ञानं नित्यत्वं तत्त्वज्ञानार्थदर्शनम् अर्थात् आत्मज्ञानविधौ एकरसास्थितिः तत्त्वस्यार्थस्वरूपस्य च परमात्मनो दर्शनं प्रत्यक्षं ज्ञानं कथितं तेन। क्षेत्रक्षेत्रज्ञयोः सरहस्यं भेदानुसन्धानमेव ज्ञानं समुच्यते। ज्ञानस्य अर्थः शास्त्रार्थः नहि। शास्त्राणां कण्ठस्थीकरणमपि नास्ति ज्ञानम्। अभ्यासस्य ताम् अवस्थां ज्ञानं मन्यन्ते महापुरुषाः यत्र तत्तत्त्वं परिज्ञातं भवति। परमात्मनः साक्षात्कारसमकालं समासादितानुभूतिः ज्ञानं कथ्यते। एतद्विपरीतं सर्वम् अज्ञानमस्ति। एवं विधिना ज्ञानादितत्त्वानाम् उपदेशे सम्यग्रूपेण कृते सत्यपि प्रस्तुत 14 योगेश्वरः श्रीकृष्णः प्रब्रवीति अर्जुन, पूर्वोक्तेषु तेषु ज्ञानेषु सर्वोत्तमं यज्ज्ञानं तत्त्वां पुनः कथयिष्यामि। योगेश्वरः पूर्वोपदेशस्य पुनरावृत्तिं कर्तुम् आरभते। यतो हि शास्त्रसुचिन्तितपुनि देखिय सविधि हृदयङ्गमीकृतमपि शास्त्रं पुनः पुनः चिन्तनीयम्। यदेव नहि यथा यथा भवान् साधनापथोपरि भविष्यति अग्रेसरः तथा तथा नूतनानुभूतयः ब्रह्मणा सम्प्राप्ताः सम्भविष्यन्ति। इदम् अवबोधनं सद्गुरुमहापुरुषाः एव प्रयच्छन्ति। अतएव श्रीकृष्णः कथयति यदहं पुनः कथयिष्यामि। सुरतिः अर्थात् स्मृतिः एतादृशं पटलमस्ति यदुपरि संस्काराणाम् अङ्कनं निरन्तरं भवति चेत् पथिकाय इष्टे प्रवेशदायकम् अवबोधनं धूम्रायते तदा तस्मिन् स्मृतिपटले प्रकृतिः अंकितायते या विनाशस्य प्रमुखं कारणम् अस्ति। अतएव पूर्तिपर्यन्तं साधकः स्वेष्टसम्बन्धं ज्ञानं पुनः पुनरावृत्या सुसंरक्षेत्। अद्यास्ति स्मृतिः सजीवा, किन्तु अग्रिमावस्थासु मिलिते प्रवेशे नेयम् अवस्था स्थास्यति। एतदर्थमेव पूज्यमहाराजाः कथयन्ति स्म यद् ब्रह्मविद्यायाः चिन्तनं प्रतिदिनं विधेहि। एकमालाम् अवश्यमेव भ्रामय।
या सचिंतनं घूर्णायते बाह्या माला नहि। एतत्तु साधकाय उपदेशः, किन्तु ये वास्तविकाः सद्गुरवः भवन्ति ते सततं तस्य पथिकस्य ससावधानं निरीक्षणं कुर्वन्ति। अन्तराले पथिकस्य आत्मजागरणेन तथा स्वबाह्यक्रियाकलापैः तम् अभिनवपरिस्थितितः सम्यक् ज्ञापयन्ति। योगेश्वरः श्रीकृष्णः अपि महापुरुषः एव आसीत्। अर्जुनः शिष्यस्थानीयः। अर्जुनः स्वरक्षार्थं कृष्णं प्रार्थयामास। अतएव योगेश्वरः श्रीकृष्णः कथयति, ज्ञानेषु अपि उत्तमोत्तमं ज्ञानं पुनः त्वदर्थं कथयिष्यामि। श्रीभगवानुवाच। परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। अर्जुन, ज्ञानेषु अपि उत्तमं ज्ञानं परमज्ञानं त्वाम् अहं पुनः समुदीरयिष्यामि। अर्थात् यत् पूर्वं मया कथितं, यद् ज्ञात्वा सर्वे मुनिजनाः संसारात् अस्मात् मुक्ताः सन्तः परां सिद्धिं लभन्ते। यदनु किमपि प्राप्तव्यं न अवशिष्यते। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च। इदं वक्ष्यमाणं ज्ञानम् उपाश्रित्य सन्निकटतः आश्रयं नीत्वा क्रियातः सम्प्रस्थाय सन्निकटं समुपाश्रित्य मम स्वरूपं प्राप्तकर्तारः जनाः सृष्ट्यादौ पुनर्जन्म न गृह्णन्ति। प्रलयकाले च अर्थात् शरीरान्तावसरे न भवन्ति व्याकुलाः। कुतो हि महापुरुषस्य अन्तस्तु तस्मिन् एव दिने सम्पद्यते यस्मिन् दिने स्वस्वरूपं प्राप्नोति। तदनन्तरं तस्य शरीरं निवासार्थम् एकगृहसदृशं सम्भवति। पुनर्जन्मनः स्थानं कुत्र वर्तते? यत्र जनाः जन्म धारयन्ति। अत उपरि कृष्णः कथयति, मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत। अर्जुन, मम महद्ब्रह्म अर्थात् अष्टधा मूलप्रकृतिः सर्वभूतानां योनिः अस्ति। तस्याञ्च अहं चेतनरूपं बीजं संस्थापयामि। उक्तजडचेतनयोः संयोगात् सर्वभूतोत्पत्तिः भवति। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्योनिः अहं बीजप्रदः पिता। कौन्तेय, सर्वासु योनिषु यावन्ति शरीराणि भवन्ति उत्पन्नानि तेषां योनिः नाम गर्भधारणकर्त्री माता अष्टभेदयुता मूलप्रकृतिः अस्ति। अहमेव बीजस्थापनकर्ता पितास्मि।
नान्या कश्चिन्माता न च पिता यावज्जडचेतनयोः संयोगो भविष्यति जन्मानि सम्भवन्ति सन्ति स्थास्यन्ति च। निमित्तं तु कोऽपि न कोऽपि भविष्यति एव। चेतनात्मा जडप्रकृतिश्च कथं संयुज्येते? अत उपरि ब्रूते कृष्णः सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। महाबाहो अर्जुन, सत्वरजो तमांसि त्रयो गुणाः प्रकृतितः समुत्पन्नाः सन्ति। त्रयो गुणाः एव इदम् अविनाशिनं जीवात्मानं शरीरे निबध्नन्ति। केन प्रकारेण? तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ। निष्पाप अर्जुन, तेषु त्रिषु गुणेषु प्रकाशकर्ता निर्विकारः सत्वगुणस्तु निर्मलत्वात् अर्थात् निर्मलवृत्तिबलेन सुखज्ञानयोः आसक्त्या आत्मानं शरीरे सम्पोषयति। सत्वगुणः अपि बन्धनमेवास्ति। अन्तरतु इदमेवास्ति यत् सुखमेकमात्र परमात्मनि विद्यते। तथा च ज्ञानं साक्षात्कारस्य नाम अस्ति। सत्वगुणवान् तावन्निबद्धोऽस्ति यावत् परमात्मनः साक्षात्कारः न भवति। रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम्। अर्जुन, रागस्य जीवितं जागृतं च स्वरूपं रजोगुण एव अस्ति। एनं त्वं कर्मसङ्गेन नाम कामनासक्तिभ्यां समुत्पन्नं जानीहि। अयं जीवात्मानं कर्मफलयोः बन्धने बध्नाति, स कर्मणि प्रवृत्तिं ददाति। तमस्त्वं ज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत। अर्जुन, समस्त देहधारिणां सम्मोहकं तमोगुणं तु अज्ञानात् समुत्पन्नं विद्धि। स तमोगुणः एनम् आत्मानं प्रमादेन व्यर्थचेष्टया आलस्येन च नाम श्व इदं करिष्यामीति भावेन निद्रया च बध्नाति। निद्रायाः नायमर्थः यत् तमोगुणी निरन्तरम् अत्यधिकं शेते। शरीरः शेते नैतत् तथ्यम्। या निशा सर्वभूतानां तस्यां जागर्ति संयमी अर्थात् जगदेवास्ति रात्रिः। तमोगुणयुक्तः व्यक्तिः एतज्जगद्रूपायां निशायां रात्रिन्दिवं व्यस्तः विद्यते। प्रकाशस्वरूपं न निरीक्षते। अचेतनतया इयमेव तमोगुणी निद्रा, यः अस्यां पाशबद्धः शेते। साम्प्रतं गुणत्रयाणां बन्धनस्य सामूहिकं स्वरूपं वर्णयति। सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य
प्रवृत्त्यतु तमः प्रमादे संजयत्युत। अर्जुन, सत्त्वगुणः सुखे नियोजयति, शाश्वत परमसुखस्य धारायां प्रवेशयति। रजोगुणः कर्मणि प्रवर्तयति, तमोगुणः ज्ञानं समाच्छाद्य प्रमादे अर्थात् अंतःकरणस्य व्यर्थचेष्टासु प्रेरयति। यदा गुणाः एकस्मिन् स्थाने तथा एकस्मिन् हृदये स्थिताः सन्ति तर्हि कथं पृथक् पृथक् विभज्यन्ते? अत उपरि योगेश्वरः कृष्णः प्रकाशयति। रजस्तमश्चाभिभूय सत्वं भवति भारत। रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा। अर्जुन, रजोगुणं तमोगुणं च प्रबाध्य सत्वगुणः प्रवर्धते, तथैव सत्वगुणं तमोगुणं च प्रबाध्य रजोगुणः वर्धते। इत्थमेव रजोगुणं सत्वगुणं च प्रबाध्य तमोगुणः समेधते। कथमेतस्य परिचयो भवेत्? यतः कदा को गुणः कार्यं करोति? सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते। ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत। यस्मिन् अवसरे शरीरेऽस्मिन् तथा अंतःकरणे सम्पूर्णेन्द्रियेषु च ईश्वरीय प्रकाशः बोधशक्तिः च उत्पद्येते तस्मिन् समये बोद्धव्यं यत् साम्प्रतं सत्वगुणः विशेषवृद्धिं प्राप्तः वर्तते। तथा लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ। अर्जुन, रजोगुणस्य विशेषवृद्धौ जातायां लोभः कार्येषु प्रवृत्तेः चेष्टा, कर्मणाम् आरम्भः, अशान्तिः अर्थात् मनसः चाञ्चल्यं, विषयभोगलालसा इमे सर्वे कुभावाः समुत्पद्यन्ते। इदानीं तमोगुणवृद्धौ किं भवति? अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। अर्जुन, तमोगुणस्य संवर्धनावसरे अप्रकाशः नाम ईश्वरीयप्रकाशोन्मुखं न गमनस्य स्वभावः। अर्थात् प्रकाशः परमात्मनः द्योतकः अस्ति। कार्यं कर्म अर्थात् यः कर्तुमर्हः प्रक्रियाविशेषः तस्मिन् न प्रवृत्तिः। अन्तःकरणे व्यर्थचेष्टानां प्रवाहः। संसारे मुग्धकारिणाः प्रवृत्तयः एव एतं सर्वं जायन्ते। एतेषां गुणानां ज्ञानेन को लाभः? यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते। यदा अयं जीवात्मा सत्वगुणस्य वृद्धिकाले शरीरं जहाति, शरीरं मृत्युं प्राप्नोति, तदा अयं जीवात्मा
उत्तमोत्तमकर्मकर्तॄणां निर्मलं दिव्यं लोकं लभते। तथा रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते। रजोगुणस्य वृद्धौ जातायां मृत्युं प्रापकः कर्मणाम् आसक्तिवतां मनुष्येषु जन्म गृह्णाति। तथा तमोगुणस्य वृद्धौ मृत्युं प्राप्तकर्ता पुरुषः मूढयोनिषु जन्म लभते। येषु मूढयोनिषु कीटपतंगादीनां योनीनां विस्तारः वर्तते। अतः गुणक्षेत्रान्तर्गतमनुष्येण सात्विकगुणयुक्तेन भवितव्यम्। प्रकृतेः सुरक्षागृहमिदं बैंकसदृशम्। भवतार्जितान् गुणान् मरणानन्तरमपि तान् गुणान् सुरक्षितरूपेण भवते पुनर्ददाति। साम्प्रतम् अस्य अवलोकय परिणामः। कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सात्विकगुणप्रेरितकर्मणः फलं सात्विकं भवति। तदेव निर्मलं सुखमयं वैराग्यादियुतं कथितमस्ति। राजसगुणस्य कर्मफलं दुःखं, तामसगुणप्रेरितं कर्मफलं अज्ञानमस्ति। तथा सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च। सत्वगुणात् समुद्यते ज्ञानम्, अर्थात् ईश्वरीयानुभूतेः नाम ज्ञानम् अस्ति। ईश्वरीयानुभूतेः प्रवाहो वहति। रजोगुणेन निस्सन्देहं लोभो वर्धते। तथा तमोगुणतः प्रमादः, मोहः, आलस्यम्, अज्ञानञ्च प्रादुर्भवति। इमे समुत्पन्नाः सन्तः कीदृशीं गतिं ददते? ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः। सत्वगुणे संस्थितः पुरुषः ऊर्ध्वमूलम् अर्थात् तदूर्ध्वमूलपरमात्माभिमुखम् अग्रेसरो भवति। निर्मलं लोकं गच्छति। रजोगुणे संस्थितः राजसः पुरुषः मध्यमश्रेणिकः मनुष्यः भवति। येषां सविधे न सात्विकं नाम सत्वगुणप्रेरितं विवेकवैराग्यञ्च न भवतः, न च अधमकोटिकीटपतङ्गादियोनिष्वपि प्रविशन्ति, प्रत्युत पुनर्जन्म प्राप्नुवन्ति। निन्दिततमोगुणान्विताः तामसाः पुरुषाः अधोगतिम् अर्थात् पशुपक्षिकीटपतङ्गादि अधमयोनिम् आसादयन्ति। अनेन प्रकारेण त्रयो गुणाः येनापि केन प्रकारेण योनिप्राप्तेः कारणानि सन्ति। ये पुरुषाः गुणान् अतिक्रमन्ते ते जन्ममरणबन्धनात् मुक्ताः जायन्ते, मम स्वरूपञ्च लभन्ते। अत उपरि कथयति कृष्णः, नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति
गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। यस्मिन् समये द्रष्टात्मा त्रिगुणातिरिक्तमपरं कमपि कर्तारं नावलोकयति तथा च गुणत्रयाद् अत्यन्तं परतः परमतत्त्वं वेत्ति तस्मिन् समये स पुरुषः मम स्वरूपं प्राप्नोति। इयं नास्ति बौद्धिकी मान्यता यत् गुणाः गुणेषु वर्तन्ते। साधनं साधयन् साधयन् आयाति एका स्थितिः यस्यां स्थितौ तस्मात् परमात् अनुभूतिः लभ्यते। यद् गुणातिरिक्तं न कोऽपि कर्ता भवति दृग्गोचरः तस्मिन् समये पुरुषः गुणत्रयातीतो जायते। नायमस्ति कल्पितमान्यता। अत उपरि कथयति योगेश्वरः गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते। पुरुषः एतत् स्थूलशरीराणाम् उत्पत्तेः कारणभूतेभ्यः गुणेभ्यः अतीतो भूत्वा जन्म मृत्यु वृद्धावस्थाः तथा सर्वप्रकारकदुःखविशेषरूपेण मुक्तः भूत्वा अमृततत्त्वस्य पानं करोति। अत्र अर्जुनः प्रश्नं चकार। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। प्रभो एतेभ्यः गुणत्रयेभ्यः अतीतः पुरुषः कैर्लक्षणैर्युक्तो भवति तथा च केन प्रकारेण आचरणम् आचरति तथा मनुष्यः केनोपायेन एतेभ्यः त्रिगुणेभ्यः अतीतो भवति। श्रीभगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। उपर्युक्तार्जुनस्य प्रश्नत्रयस्य उत्तरं ददानः योगेश्वरः श्रीकृष्णः उक्तवान्। अर्जुन, यहाँ पुरुषः सत्वगुणस्य कार्यरूपम् ईश्वरीय प्रकाशः रजोगुणस्य कार्यरूपं प्रवृत्तिः तमोगुणस्य च कार्यरूपे मोहे प्रवृत्तिं न अनुचितं मन्यते न च निवृत्ते सति तेषां कामनाम् एव करोति तथा उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते। यहाँ पूर्वोक्त प्रकारेण उदासीनवत् त्रिगुणैः विचालितो न कर्तुं शक्येत गुणाः गुणेषु वर्तन्ते एवं यथार्थतो ज्ञानं लब्ध्वा तया स्थित्या न भवति चलायमानः तदैव स गुणातीतो भवति। समदुःखसुखः स्वस्थः
समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस् तुल्यनिन्दात्मसंस्तुतिः। योनवरतं स्वस्मिन् अर्थात् आत्मभावे विद्यमानः अस्ति, सुखे दुःखे च समभावो भवति, लोष्ठे प्रस्तरे सुवर्णे च समानभावो वर्तते, धैर्यवान् अस्ति, यः प्रियमप्रियं च तुल्यं जानाति, स्वनिन्दास्तुतौ चापि समानभावो वर्तते, अपरञ्च मानापमानयोस्तुल्यस् तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते। यः मानापमाने च समः, मित्रे शत्रौ चापि समः, स सर्वारम्भात् विरहितः सन् गुणातीतः पुरुषः कथ्यते। 22तमश्लोकतः 25तमश्लोकं यावत् गुणातीतपुरुषाणां लक्षणानि आचरणानि च वर्णितानि। यदसौ पुरुषः चलायमानो न भवति, गुणैः न विचाल्यते, स्थिरः सन्तिष्ठते, इदानीं गुणात् अतीतभवनस्य विधिः प्रस्तूयते। मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते। यः पुरुषः अव्यभिचारिण्या भक्त्या अर्थात् इष्टादतिरिक्तान्यसांसारिकस्मरणात् सर्वथा रहितो भूत्वा योगद्वारेणार्थात् उक्तनियतकर्मद्वारा निरन्तरं मां भजति, स गुणत्रयं सम्यग्रूपेण उल्लङ्घ्य परब्रह्मणि सारूप्यं लब्धुम् अर्हः भवति। यस्यास्ति नाम कल्पः, ब्रह्मणा सह एव एकाकी भावभवनमेव वास्तविकः कल्पः समुच्यते। अनन्यभावेन नियतकर्मणाम् आचरणं विना कोऽपि गुणातीतो न भवति। अन्ततः योगेश्वरः ददाति निर्णयम्। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। अर्जुन, तस्य अविनाशिनः ब्रह्मणः अर्थात् येन सः कल्पं करोति, यस्मिन् गुणातीतः सः एकीभावेन प्रविशति, तस्य अमृतस्य शाश्वतधर्मस्य उक्ताखण्डैकरसानन्दस्य आश्रयः अहमस्मि। अर्थात् परमात्मस्थितः सद्गुरुः एव एतेषाम् अस्ति समाश्रयः। आसीत् कृष्णः योगेश्वरः एकः। इदानीं चेत् भवतः कृते अव्यक्तस्य अविनाशिनः ब्रह्मणः शाश्वतधर्मस्य अखण्डस्य एकरसानन्दस्य आवश्यकता वर्तते, तर्हि कस्यचित् तत्त्वस्थितस्य अव्यक्तपुरुषस्य शरणम् आश्रयणीयम्। तद्द्वारेणैव गुणातीतता सम्भवा परिलक्ष्यते। निष्कर्षः, अस्य अध्यायस्य आरम्भे योगेश्वरेण श्रीकृष्णेन उक्तं यत् अर्जुन, ज्ञानेषु अपि अत्युत्तमं परमं ज्ञानं पुनः त्वदर्थं वक्ष्यामि।
यत् श्रुत्वा मुनिजनाः उपासनाद्वारेण मम स्वरूपं लभन्ते। पुनः सृष्ट्यादौ ते जन्म न गृह्णन्ति, किन्तु शरीरस्य निधनं तु अनिवार्यम्। तस्मिन् समये ते न भवन्ति व्यथिताः। ते वस्तुतः शरीरं तस्मिन्नेव दिने परित्यजन्ति यस्मिन् दिने स्वरूपस्य प्राप्तिः भवति। स्वरूपप्राप्तिस्तु चलति, जीवन एव भवति, किन्तु शरीरान्तकालेऽपि ते न भवन्ति व्यथिताः। प्रकृतितः जायमानाः रजस्सत्त्वतमश्चेति त्रिगुणाः एवम् इमं जीवात्मानं शरीरे निबध्नन्ति। गुणद्वयं प्रबाध्य तृतीयस्य गुणस्य संवर्धनं सम्भवमस्ति। गुणाः परिवर्तनशीलाः सन्ति। प्रकृतिः या अनादिः अस्ति नेयं नष्टा भवति, प्रत्युत गुणानां प्रभावः निवारयितुं सम्भवः। गुणाः मनसि प्रभावं कुर्वन्ति। यदा सत्त्वगुणस्य वृद्धिः भवति तदा तदेश्वरीयप्रकाशः बोधशक्तिश्च वर्तते। रजोगुणो रागात्मकः अस्ति, तस्मिन् समये कर्मणि जायते लोभः, विद्यते च आसक्तिः अन्तःकरणे। तमोगुणस्य प्रवृत्तेः कार्यरूपे आलस्य प्रमादौ समाच्छादयतः। सत्वस्य वृद्धौ मृत्युं प्राप्तः पुरुषः उपरिष्टात् निर्मललोके जन्म लभते। रजोगुणस्य वृद्धौ मनुष्यः मानवयोनौ एव पुनरावर्त्य समाव्रजति। तमोगुणस्य च वृद्धिकाले मनुष्यः शरीरं परित्यज्य पशुकीटपतङ्गादि अधमां योनिं प्राप्नोति। अत एव क्रमशः मनुष्यैः सात्विकं गुणाभिमुखं गन्तव्यम्। वस्तुनस्त्रयो गुणाः यस्यापि कस्याः योनेः कारणानि सन्ति। गुणाः एव आत्मानं शरीरे निबध्नन्ति। अतः गुणेभ्यः अतीतेन भवितव्यम्। ये पुरुषाः यतो भवन्ति मुक्ताः तत्स्वरूपं वर्णयन् योगेश्वरेणोक्तं यद् अष्टधा मूलप्रकृतिः गर्भधारयित्री मातास्ति, अहञ्च बीजरूपेण पितास्मि। नान्या कश्चित् माता नान्यः कश्चित् पिता। यावद् अयं क्रमः चलिष्यति तावत् चराचरे जगति अस्मिन् निमित्तरूपेण कश्चिन्न कश्चित् मातापिता रूपेण भविष्यन्तौ स्तः। किन्तु यथार्थतः माता प्रकृतिः, पिता च अहम्। अस्मिन् सन्दर्भे प्रश्नत्रयं प्रास्तौत् अर्जुनः। गुणातीतस्य पुरुषस्य किं लक्षणम्, आचरणं च किम्? केनोपायेन मनुष्यः गुणत्रयातीतो भवति? अनया रीत्या योगेश्वरः श्रीकृष्णः गुणातीतपुरुषस्य लक्षणम् आचरणं च वर्णितवान्। अन्ततो गुणातीतविधौ साफल्यस्य उपायञ्च अपि उक्तवान्। यः पुरुषः अव्यभिचारिण्या भक्त्या योगेन च निरन्तरं मां भजते स त्रिगुणातीतो भवति। नान्यस्य कस्यापि चिन्तनम् अकुर्वन् सततम् इष्टस्य चिन्तनमस्ति अव्यभिचारिणी भक्तिः। यः संसारस्य संयोगवियोगाभ्यां सर्वथा रहितो भवति तस्यैव नाम योगोऽस्ति। तयोः कार्यरूपे परिणमनप्रणाल्याः नाम कर्म अस्ति। यज्ञः येन सम्पन्नः भवति स क्रियात्मकाचरणं कर्म समुच्यते। अव्यभिचारिण्या भक्त्या तन्नियतकर्माचरणेनैव पुरुषः गुणत्रयातीतो भवति। अतीतो भूत्वा च ब्रह्मणा सह
एकीभावं समुपलभ्य पूर्णकल्पं प्राप्तं कर्तुं योग्यो भवति। गुणाः यस्मिन् मनसि प्रभवन्ति तेषां विलयेषु ब्रह्मणा सह एकीभावः निष्पद्यते। अयमेव वास्तविककल्पः। अतः भजनं विना न कोऽपि गुणातीतो भवितुं शक्नोति। अन्ततः योगेश्वरः श्रीकृष्णः निर्णयं ददाति यत् सगुणातीतः पुरुषः यः ब्रह्मणा सह एकीभावे स्थितः भवति तस्य ब्रह्मणः अमृततत्त्वस्य शाश्वतधर्मस्य अखण्डैकरसानन्दस्य च अहमेव आश्रयः अस्मि, अर्थात् प्रधानकर्तास्मि। साम्प्रतन्तु कृष्णः तत्याज भूलोकम्, तदाश्रयः अपि जगाम। तदा तु महतः सन्देहस्य तथ्यमस्ति, सः आश्रयः साम्प्रतं क्व प्राप्स्यति? किन्तु नहि, श्रीकृष्णः स्वपरिचयं दत्तवान् अस्ति। आसीत् असौ एकः योगीस्वरूपस्थः महापुरुषः। शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् इति अर्जुनः कथितवान् आसीत्। अहं भवतः शिष्योऽस्मि, भवच्छरणागतोऽस्मि, मां सम्भालय। स्थले स्थले भगवान् कृष्णः स्वपरिचयम् अपि अददात्। स्थितप्रज्ञस्य महापुरुषस्य लक्षणानि अवर्णयत्। तैः सह स्वतुलनां कृतवान्। अतः स्पष्टमस्ति यत् श्रीकृष्णः एको महात्मा योगी चासीत्। इदानीं यदि भवान् अखण्डम् एकरसानन्दं शाश्वतधर्मामृततत्त्वं च काङ्क्षति तर्हि एतस्य सर्वस्य प्राप्तेः स्रोतः मात्रैकसद्गुरुः एवास्ति। केवलं पुस्तकाध्ययनेन न कोऽपि लब्धुं शक्नोति। यदा असौ महापुरुषः स्वयम् आत्मा सन्निभो भूत्वा रथं वाहयति तदा शनैश्शनैः अनुरागिणं सञ्चालयन् यस्मिन् स्वयं विद्यते तत्स्वरूपं यावत् प्रापयन्ति। मात्र सः एव एकः माध्यमः अस्ति। अनेन प्रकारेण योगेश्वरः श्रीकृष्णः आत्मानं सर्वाश्रयं प्रतिपादयन् अस्य 14 समापनं चकार, यत्राध्याये गुणानां विस्तरेण वर्णनमस्ति। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम 14 इति श्रीमत्परमहंसपरमानन्दस्य शिष्यस्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये गुणत्रयविभागयोगो नाम 14 हरिः ॐ तत्सत्।